ॐ खड्गं चक्रगदेषु चापपरिघां शूलं भुशुण्डिं शिरा शङ्खं सन्दधतिं करै स्त्रीनयनां सर्वाङ्गभूषाभृताम् नीलास्मद्दुतिपाददशकां शिवे महाकालिकां जामस्तौ च सपिते हरौ कमलजो हन्तुं मधुं कैटवम् अक्षस्त्रगवरदुं गदेशकुलिशं पद्मं धनुषकुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शनेन च ददति हस्ते प्रसन्नाननां शिवे शैरिवमर्दनीमिह महालक्ष्मी सरोजास्थितां घण्टा शूलानि शङ्खमुसले चक्रं धनु सायकं हस्ता जैर्दधतिं घनान्तविल सच्चितां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगता मारारभूतां पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनीं महाकाली महालक्ष्मी महासरस्वती जगदम्बार्पणमस्तु अम्बिकार्पणमस्तु दुर्गार्पणमस्तु। ॐ तत्सत् ॐ तत्सत् ॐ तत्सत्।